ॐ हरिः ॐ स्वस्तिनिन्द्रो बृहस्पतिः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वां मरुदः वृष्टिमातरः शुभं यावानो विदतेषु जग्मया अग्निर्जिह्वा मनवः सोरक्षसो विश्वेनो देवा अवसागमन्निदं यं यो शान्तिरन्तरिक्ष शान्ति पृथ्वी शान्तिराप शान्तिरुग्यदयः शान्तिः वनस्पतयः शान्तिः विश्वदेवाः शान्तिः स्वर्गं शान्तिरेव शान्ति क्षमा शान्तिरेधिः यतो यतः शमीहसि ततो नो अभयं कुरुं शन्यं प्रजाभ्यो पशुभ्यः सुशान्तिर्भवतु ॐ शान्ति शान्ति सुशान्तिर्भवतु।